जा श्वेतपद्मासना जा ब्रह्माच्युतशङ्कर प्रभृतिभिः सदा वन्दिता सा मां पातु सरस्वती भगवती। सरस्वती साधिपत्याधिदेवताय सरस्वती विद्वाय देवः ॐ आं ह्रीं क्रूं गं रं रं सं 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 हं सं साधिपत्याधिदेवताय सरस्वती विद्वाय सर्वेन्द्रियाणि ॐ आं ह्रीं क्रूं गं रं रं सं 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 हं सं साधिपत्याधिदेवताय सरस्वती विद्वाय चक्षुश्रोत्रघ्राणस्थान पञ्चतत्त्वानि सुखं चिरं तिष्ठन्तु स्वाहा। ॐ सरस्वती विद्महे वाग्देवताय धीमहि तन्नो वाणी प्रचोदयात्। ॐ सरस्वती विद्महे वाग्देवताय धीमहि तन्नो वाणी प्रचोदयात्। ॐ सरस्वती विद्महे वाग्देवताय नमः। पादासनं नमः। ॐ सरस्वती देवी। ॐ गंगा गोदावरी देवा शिवया देवी तथा तन्त्रे पुरुषमे। ॐ सरस्वती देवी शुद्धगंगाजलं स्नापयामि। ॐ सरस्वती देवी गोभूतगरिमभूषितशुद्धपञ्चामृतेन स्नापयामि। अन्नं तदे देवी वाससीते विनिर्मते। सरस्वती देवी समर्पयामि। ॐ सूत्रेण सङ्गीतमालापुष्पं समन्वितं श्रीयुक्तं नमसितं समर्पयामि। श्रीखण्डचन्दनं दिव्यं सुतां सुमनोहरं वीरे परं सम्पत्तिनुयताम्। ॐ सरस्वती पुष्पमाल्यां समर्पयामि। ॐ श्रीखण्डचन्दनं दिव्यं सीतां सुमनोहरं वीरे परं सुरसेतं प्रीत्यर्थं। ॐ कज्जल कामिनी काम्यं कज्जल कामिनी काम्यं कामिनी कामरञ्जनं नेत्रयोरञ्जनार्थायं कज्जलं प्रतिबृहतां। बन्धुककुसुमवासा मालार्कदितिरञ्जनं मुखशोभाम्यहं देवी आलस्यं प्रतिबृहताम्। ॐ अरूपाय स्वरूपाय दिव्यरूपाय ते नमः। मुखावलोकनं कुर्यात् अर्पणाय निवेदय।